जप्तिले एते जप्तिला भगवते श्री विष्णवे नमः। एते जप्तिला भगवते श्री विष्णवे नमः। एते जप्तिला भगवते श्री विष्णवे नमः। फूल दियो। तुलसी पात मंगल। एतान् पुष्पान् भगवते श्री विष्णवे नमः। एतान् पुष्पान् भगवते श्री विष्णवे नमः। एतान् पुष्पान् भगवते श्री विष्णवे नमः। जल। एतान् गंध पुष्प धूप दीप तांबूल यथाभाग नानाविध नैवेद्यान् भगवते श्री विष्णवे नमः। इदम आचमनीयं भगवते श्री विष्णवे नमः। फूल लिए। एक पुष्पांजलि भगवते श्री विष्णवे नमः। ठीक है, सीख जेतै बादमे फेर। कनि, हाँ। नमोद्य साइडे में राखल। माघे मासे शुक्ले पक्षे पंचम्यां तिथौ काश्यप गोत्रस्य मम अपन नाम है कुमारस्य साङ्ग सायुध सवाहन सपरिवाराय सकल विद्यार्थी नाम श्री शारदा पूजन संकल्प अहं करिष्ये। कितना दिए? अक्षत लिया। नमः भूर्भुवस्वः शांति कलश गणेश इहागच्छतम यह तिष्ठतम। कलश जल लिए। एतान् पाद्य अर्घ आत्मन्यम स्नान्यम पुनरात्मन्यम शांति कलश गणेशाय नमः। एतान् पाद्य अर्घ आत्मन्यम स्नान्यम पुनरात्मन्यम शांति कलश गणेशाय नमः। चानन लिए। लेपनम शांति कलश गणेशाय नमः। इदमन लेपनम शांति कलश गणेशाय नमः। इदमन लेपनम शांति कलश गणेशाय नमः। अभी लगा, इनमें लगा दो, है ना? शांति कलश गणेशाय नमः। अच्छा जी। इदम अक्षतम शांति कलश गणेशाय नमः। इदम अक्षतम शांति कलश गणेशाय नमः। इदम अक्षतम शांति कलश गणेशाय नमः। खोल दियो। एतान् पुष्पान् शांति कलश गणेशाय नमः। एतान् पुष्पान् शांति कलश गणेशाय नमः। एतान् पुष्पान् शांति कलश गणेशाय नमः। जल। एतान् गंध पुष्प धूप दीप तांबूल यथाभाग नानाविध नैवेद्यान् शांति कलश गणेशाय नमः। इदम पुष्प माल्यम शांति कलश गणेशाय नमः। राख, ओतै राख। नमः भूर्भुवस्व लक्ष्मी यहाँ गच्छतम। ओतऽ कुछ राखे वाला। एतान् पाद्य अर्घ आत्मन्यम स्नान्यम पुनरात्मन्यम श्री लक्ष्मी नमः। एतान् पाद्य अर्घ आत्मन्यम स्नान्यम पुनरात्मन्यम श्री लक्ष्मी नमः। एतान् पाद्य अर्घ आत्मन्यम स्नान्यम पुनरात्मन्यम श्री लक्ष्मी नमः। आनंद। इदमन लेपनम श्री लक्ष्मी नमः। इदमन लेपनम श्री लक्ष्मी नमः। इदमन लेपनम श्री लक्ष्मी नमः। इदम सिंदूराभरणम श्री लक्ष्मी नमः। अभी लगा। इदम अभिराभरणम श्री लक्ष्मी नमः। इदम अभिराभरणम श्री लक्ष्मी नमः। इदम अभिराभरणम श्री लक्ष्मी नमः। अच्छा जी। इदम अक्षतम श्री लक्ष्मी नमः। इदम अक्षतम श्री लक्ष्मी नमः। इदम अक्षतम श्री लक्ष्मी नमः। खोल दिए। एतान् पुष्पान् श्री लक्ष्मी नमः। एतान् पुष्पान् श्री लक्ष्मी नमः। एतान् पुष्पान् श्री लक्ष्मी नमः। जल। एतान्। गंध पुष्प धूप दीप तांबूल यथाभाग नानाविध नैवेद्यान श्री लक्ष्मी नमः। इदम आत्मनियम श्री लक्ष्मी नमः। फूल लिए एक पुष्पांजलि श्री लक्ष्मी नमः। अक्षत नमः भूर्भुवस्वः आदि पुरुष नमः भूर्भुवस्वः इंद्रादि दशदिक पाली यह गच्छतम यह तिष्ठतम। जल्दी एतानि पाद्य अर्घ आत्मनियम स्नान्यम पुनरात्मनियम श्री आज इंद्रादि दशदिक पाली भ्यो नमः। एतानि पाद्य अर्घ आत्मनियम स्नान्यम पुनरात्मनियम इंद्रादि दशदिक पाली भ्यो नमः। एतानि पाद्य अर्घ आत्मनियम स्नान्यम पुनरात्मनियम इंद्रादि दशदिक भ्यो नमः। सानंदी चार आदमी इदमन लेपनम इंद्रादि दशदिक पाली भ्यो नमः। इदमन लेपनम इंद्रादि दशदिक पाली भ्यो नमः। इदमन लेपनम इंद्रादि दशदिक पाली भ्यो नमः। इदम अग्राभरणम इंद्रादि दशदिक पाली भ्यो नमः। इदम अग्राभरणम इंद्रादि दशदिक पाली भ्यो नमः। इदम अग्राभरणम इंद्रादि दशदिक पाली भ्यो नमः। इदम अक्षतम दिक् पाली भ्यो नमः। इदम अक्षतम इंद्रादि दशदिक पाली भ्यो नमः। इदम अक्षतम इंद्रादि दशदिक पाली भ्यो नमः। फूल एतानि पुष्पाणि इंद्रादि दशदिक पाली भ्यो नमः। एतानि पुष्पाणि इंद्रादि दशदिक पाली भ्यो नमः। एतानि पुष्पाणि इंद्रादि दशदिक पाली भ्यो नमः। जल्दी एतानि गंध पुष्प धूप दीप तांबूल यथाभाग नानाविध नैवेद्यान इंद्रादि दशदिक पाली भ्यो नमः। इदम आत्मनियम इंद्रादि दशदिक पाली भ्यो नमः। फूल एक पुष्पांजलि इंद्रादि दशदिक पाली भ्यो नमः। अच्छा नमः भूर्भुवस्सुः सूर्यादि नवग्रहे यहाँ गच्छतम। एतानि पाद्य अर्घ आत्मनियम स्नान्यम पुनरात्मनियम सूर्यादि नवग्रहे भ्यो नमः। एतानि पाद्य अर्घ आत्मनियम स्नान्यम पुनरात्मनियम सूर्यादि नवग्रहे भ्यो नमः। एतानि पाद्य अर्घ आत्मनियम स्नान्यम पुनरात्मनियम सूर्यादि नवग्रहे भ्यो नमः। एतानि पाद्य अर्घ आत्मनियम स्नान्यम पुनरात्मनियम सूर्यादि नवग्रहे भ्यो नमः। इदमन लेपनम सूर्यादि नवग्रहे भ्यो नमः। इदमन लेपनम सूर्यादि नवग्रहे भ्यो नमः। ई वाला देखिए कनी देर में गायब हो जाता तब ई वाला। इदम अबराभरणम सूर्यादि नवग्रहे भ्यो नमः। इदम अबराभरणम सूर्यादि नवग्रहे भ्यो नमः। इदम अबराभरणम सूर्यादि नवग्रहे भ्यो नमः। आइयो माला सब कहाँ गेल छ जे 10 गो रहि जाइ छै। अक्षतम सूर्यादि इदम अक्षतम सूर्यादि नवग्रहे भ्यो नमः। इदम अक्षतम सूर्यादि नवग्रहे भ्यो नमः। इदम अक्षतम सूर्यादि नवग्रहे भ्यो नमः। फूल दिए एतानि पुष्पाणि सूर्यादि नवग्रहे। भ्यो नमः। एतान् पुष्पान् सूर्यादि नवग्रहेभ्यो नमः। एतान् पुष्पान् सूर्यादि नवग्रहेभ्यो नमः। जल एतान् गंध पुष्प धूप दीप तांबूल रसाभार नानाविध नैवेद्यान् सूर्यादि नवग्रहेभ्यो नमः। इदम् आत्मनयम सूर्यादि नवग्रहेभ्यो नमः। सूर्य एक पुष्पांजलि सूर्यादि नवग्रहेभ्यो नमः। अक्षत्रिय नमः। भूर्भुवस्वः सरस्वती इह गच्छतम यः तिष्ठतम। जल एतान् साध्य अर्घ आत्मन्यम स्नान्यम पुनरात्मन्यम श्री सरस्वती नमः। एतान् साध्य अर्घ आत्मन्यम स्नान्यम पुनरात्मन्यम श्री सरस्वती नमः। एतानि साध्य अर्घ आत्मन्यम स्नान्यम पुनरात्मन्यम श्री सरस्वती नमः। चंदन इदमन लेपनम इदम श्वेत वस्त्रम बृहस्पति देवतम श्री सरस्वती नमः। चंदन रखन श्री सरस्वती नमः। दही सार के बुलाए लाइव दही सार के हम कई आदमी हाय हेलो सब करे में लाग गेल है रे। देखी जी रोशनो तो देख लेल कम से कम ज्वाइन चाहे तो ज्वाइन कर दही की रे ज्वाइन की सारी कथी होले नहीं हो रहले कहले इंस्टाग्राम है ना नहीं फेसबुक की कह रहल ओ सेंड करे लेल कह रहल ने कहिए दही इहो देख लेते। चल जल्दी जल्दी देखिए जाओ लगते खुल गेल मूर्ति के मुंह देख ले। रीना वाली मैया रीना वाली मैया की जय। बहुत मस्त मूर्ति फोटो खींचना मंगना देता। अच्छा फोटो खींचना देखी मूर्ति के देखी इदमन लेपनम श्री सरस्वती नमः। इदमन लेपनम श्री सरस्वती नमः। इदमन लेपनम श्री सरस्वती नमः। अभी इदम अभिराभरणम श्री सरस्वती नमः। इदम अभिराभरणम श्री सरस्वती नमः। इदम अभिराभरणम श्री सरस्वती नमः। अक्षत इदम अक्षतम श्री सरस्वती नमः। इदम अक्षतम श्री सरस्वती नमः। इदम अक्षतम श्री सरस्वती नमः। फूल दियो। एतां पुष्पाणि श्री सरस्वती नमः। एतां पुष्पाणि श्री सरस्वती नमः। एतानि पुष्पाणि श्री सरस्वती नमः। इदम पुष्प माल्यम श्री सरस्वती नमः। साइड से लगा दो ये रह जाते हैं सब। जल गंध पुष्प धूप दीप तांबूल यथाभाग नानाविध नैवेद्याम श्री इदम आत्मनियम श्री सरस्वती नमः। फूल दिया कोई जगह एक पुष्पांजलि श्री सरस्वती नमः। अक्षत्रिय नमः। भूर्भुवस्सः लेखनै पुस्तिका यहाँ गच्छतम यह तिष्ठतम। किताब पर पूजा आरती भऽ जेतै तकर कुछ बड़ा अभी जल दिया। एतान पाद्य अर्घ आत्मन्यम स्नान्यम पुनरात्मन्यम लेखनै पुस्तिका ध्यान नमः। एतान पाद्य अर्घ आत्मन्यम स्नान्यम पुनरात्मन्यम लेखनै पुस्तिका ध्यान नमः। एतान पाद्य अर्घ आत्मन्यम स्नान्यम। पुनरात्मनियम लेखने पुस्तिका ध्यान नमः चानन दियो। इदमन लेपनम लेखने पुस्तिका ध्यान नमः। इदमन लेपनम लेखने पुस्तिका ध्यान नमः। इदमन लेपनम लेखने पुस्तिका ध्यान नमः। अभी इदम अग्राभरणम लेखने पुस्तिका ध्यान नमः। इदम अग्राभरणम लेखने पुस्तिका ध्यान नमः। इदम अग्राभरणम लेखने पुस्तिका ध्यान नमः। अच्छा, इदम अक्षतम लेखने पुस्तिका ध्यान नमः। इदम अक्षतम लेखने पुस्तिका ध्यान नमः। फूल एतान पुष्पान लेखने पुस्तिका ध्यान नमः। एतान पुष्पान लेखने पुस्तिका ध्यान नमः। एतान पुष्पान लेखने पुस्तिका ध्यान नमः। जल दिया यहाँ पर लियो। एतान गंध पुष्प धूप दीप तांबूल यथाभाग नानाविध नैवेद्यान लेखने पुस्तिका ध्यान नमः। इदम आत्मनियम लेखने पुस्तिका ध्यान नमः। फूल हेलो, आब एको आदमी नहि। पूछै छियै। एक पुष्पांजलि लेखने पुस्तिका ध्यान नमः।